श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम्। हिरण्याक्षे पौत्रीप्रवरवपुषा देव भवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मधुरिपो विधातारं सखलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगात्यैरणिधनम् वरल्लब्ध्वा दृप्तो जहदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्राब्दहरत दिवन् त्वामगणयन् निहन्तुं त्वां भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भिया यातं मत्वा सखलु जितकाशीनिववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वेणापाणेरधिगत भवद्भक्तिमहिमा स वै जात्या दैत्यः शिशुरपि समेत्यन् त्वयि रतिम् गतस्त्वद्भक्तानां वरद परमोदाहरणताम् सुरारीणां हास्यन् तव चरणदास्यन्निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरसि शिक्षच्चिरममुम् गुरुप्रोक्तं चासाविदमिदभद्राय दृढमित्यपाकुर्वन् सर्वन् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठं किमति परिपृष्ठेत तनये भवद्भक्त्युवर्यामभिगदति पर्याकुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यतुनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्द्रष्टोऽप्यननशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासन्निध्ये स पुनरनुगान्त्यैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलं त्वत्स्तुतिपरं रुषान्धः प्रौहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलम् स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत् अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्वस्थम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासीन् मृडय माम् इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनं नाम
चतुर्विंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम्। स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कथाप्यश्रुतम् कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महासम्रम्भिनि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो। किं भीषणमेतदद्भुतमित्युविभ्रान्तचित्ते सुरे। विस्फूर्जद्धवलोग्ररोम विकसद् वर्ष्मा समाजृम्भथाः। तप्तस्वर्णसवर्णघूर्णदधिरुक्षाक्षं सटाकेसरप्रोत्कम्पप्रणिकुम्भिताम्बरमहाजीयातवेदौ वपुः। व्याप्तौ व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गमदृश्यमान सुमहादंष्ट्रायुगोढामरम्। उत्सर्पद्वलिभङ्गभीषणहनुं हृस्वस्थवीयस्तर ग्रीवं पीवरदोषशतोद्गतनखक्रूरां दूरोल्बणम्। व्योमोल्लङ्घि घनाघनोपमघनप्रध्वाननिर्धावित स्पर्धालुप्रकरन्नमामि भवतस्तन्नारसिंहौ वपुः। नूनौ विष्णुरयन्निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधृता दोर्भ्यां पृथुभ्याममुम्। वीरो निर्गलितोऽथ खड्गपलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतन् त्वामहो। भ्राम्यन्तन्दिदिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्या जवाद्वारेथोरुयुगे निपात्य नखरान् युत्थाय वक्षो भुवि। निर्भिन्दन्नधिगर्भनिर्भरगलद्रक्ताम्बुबद्धोत्सवम् पायं पायमुदैरयो बहुजगत्संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाखाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुधिकुलिं व्यालोलशैलोत्करम् प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां दधौ। तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वां मध्ये सभमिद्धकोपमुषितुं दुर्वारगुर्वारवम्। अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरञ्च वासवमुखाः प्रत्येकमस्तोषत। भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः। शान्तस्त्वङ्करमस्य मूर्ध्नि समधा स्तोत्रैरथोद्गायतः तस्या कामधियोऽपि ते निधवरल्लोकाय चानुग्रहम्। एवन्नाटितरौद्रचेष्टितविभो श्रीतापनीयाभितश्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परालङ्घयेत्
प्रह्लाद प्रिय हे मरुपुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु।